नागस्तोत्रम्। ॐ ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकीप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्तिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। नागस्तोत्रं सम्पूर्णम्।